अथर्ववेदीयं सामनस्य सूक्तम्। ॐ सहृदयं सामनस्यमविद्वेषं कृणोमि वः अन्यो अन्यमभिहर्यता वत्सं जातमिवाघ्न्या। ॐ अनुव्रतः पितुः पुत्रो मात्रा भवतु सम्मनाः जायापत्ये मधुमतीं वाचं वदतु शन्तिवाम्। ॐ मा भ्राता भ्रातरं द्विक्षन् मा स्वसारमुतस्वसा संयञ्च सव्रता भूत्वा वाचं वदत भद्रया। ॐ येन देवा न वियन्ति नो च विद्विषते मिथः तत्कृण्मो ब्रह्म वो गृहे संज्ञानं पुरुषेभ्यः। ॐ जायस्वन्तश्चित्तिनो मामियौष्टा सम्राधयन्तः सधुराश्चरन्तः अन्यो अन्यस्मै वल्गुवदन्त एतसध्रीचीनान् वः सम्मनसस्कृणोमि। ॐ समानी प्रपा सहवो न भागः समाने योक्त्रे सहवो युनज्मि संयञ्चोऽग्निं सपर्यतारानाभिमिवाभितः। ॐ सध्रीचीनान् वः सम्मनसस्कृणोमि एकसृष्टीन् संवननेन सर्वान् देवा इवामृतं रक्षमाणाः सायं प्रातः सौमनसो वो अस्तु। इति सामनस्य सूक्तम्।